अवतु वक्तारम्। ओम शांति शांति शांति। वरुणस्वरः सामसन्धानः इत्युक्तस्येक्षाध्यायः। सहनौ यशः सहनौ ब्रह्मवर्चसं अतः तस्य भुङ्गिताया उपनिषदं व्याख्यास्यामः। पंचस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधिप्रथमध्यात्मम् कामः स पुंसिका नित्याशक्यते। अतादिलोकं पृथिवीपूर्वरूपं द्यौरुत्तररूपम् आकाशस्वन्दिः वायुस्सन्धानम् इत्यदिलोकम् अतादिज्योतिषम् अग्निपूर्वरूपम् आदित्यरुत्तररूपम् आकाशसन्धिः वैद्युतसन्धानम् इत्यदिज्योतिषम् अथादिविद्यम् आचार्यपूर्वरूपम् अन्देवास्युत्तररूपम् विद्यासन्धिः प्रवचनगुं सन्धानम् इत्यदिविद्यम् अथादिप्रथम् मातापूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रवचनगुं सन्धानम् इत्यदिप्रथम् अचाध्यात्मम् अतराहणपूर्वरूपम् उत्तराहणरुत्तररूपम् वाक्सन्धिः जिह्वा सन्धानम् इत्यध्यात्मस्तुपरिमामहासपुंसिकाः य एवमेतामहासपुंसिका इत्याख्याता वेदा सन्धीयते प्रजया बल्भिः ब्रह्मवच्चसेनान्नाद्येन सुवर्धेन लोकेन यत्कण्ठतां वृषभो स्वरूपः छन्दोभ्योऽमृताः सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवतारणो भूयासं शरीरं मे विशर्षणं जिह्वा मे मधुमत्तमां कर्णाद्याम्बोरिशुभं ब्रह्मणः कोशोऽधिमेतया विहितः श्रुतं मे गोपाय आवहन्ति वृतन्वाणा कुर्वाणा चीरमात्मनः वासागुं शिवमनापश्च अन्नपाने च सर्वदा ततो मे श्रियमावः लोपसा पशुभिः सह स्वाहा आमायन्तु प्रभृतिः स्वाहा यतो जने तानि स्वाहा श्रेयान्वस्य तोषानि स्वाहा प्रविदानि स्वाहा स्वाहा सहस्रसाके विपदाहं त्वयि स्वाहा यथा प्रवतायन्ति यथा मासार्जरम् एवं मां ब्रह्मचारिणः दातराजन्तु सर्वतः स्वाहा पृथिवेशोऽसि प्रमावाहि प्रमापत्यस्व भूर्भुवस्सु वरिदिवा एता शिष्यो